जय जय श्री आञ्जनेय केसरि प्रियनन्दन वायुकुमार ईश्वरपुत्र पार्वती गर्भसम्भूत वानरनायक सकलवेदशास्त्रपारग सञ्जीवी पर्वतोत्पाटन लक्ष्मणप्राणरक्षक गुहप्राणदायक सीतादुःखनिवारण ध्यानमाली शापविमोचन दुर्दण्डी बन्धविमोचन नीलमेघराज्यदायक सुग्रीवराज्यदायक भीमसेनाग्रज धनुञ्जय ध्वजवाहनकालनेमि संहार मैरावणमर्दन वृत्रासुरभञ्जन सप्तमन्त्रिसुतध्वंसन इन्द्रजितवधकारण अक्षकुमारसंहार लङ्किणीभञ्जन रावणमर्दन कुम्भकर्णवधपरायण जम्बुमाली निगदानवालि निबर्हण राक्षसकुलदाहन अशोकवनविदारण लङ्कादहक शतमुखवधकारण सप्तसागरकालसेतुबन्धन निराकार निर्गुणसगुणस्वरूपा हेमवर्ण पीताम्बरधर सुवर्चला प्राणनायक त्रयस्त्रिंशत्कोट्यद्भुत रुद्रगणपोषक भक्तपालन चतुर कनककुण्डलाभरण रत्नकिरीटहारनूपुरशोभित रामभक्तितत्परा हेमरम्भावन विमारवज्रक्षन्ताकितमेघवाहन नीलमेघश्याम सूक्ष्मकाय महाकाय बालसूर्यग्रसन ऋष्यमूकगिरिनिवासक मेरुपीठकार्चन द्रान्ति सदायुधधर चित्रवर्ण विचित्र सृष्टि निर्माणकर्ता अनन्तनाम दशावतार अघटनाघटन समर्थ अनंत ब्रह्मांड नायक दुर्जन संहार सज्जन रक्षक देवेन्द्र वंदित सकल लोकाराध्य सत्य संकल्प भक्त संकल्प पूरक अति सुकुमार देह आकर्धम विनोदलेपना कोटि मन्मथाकार रणकेळि मर्तन विजृंभमाण सकल लोक कुक्षिंभर सप्तकोटि महामंत्र तंत्र रूप भूत प्रेत पिशाच शाकिनी ढाकिनी विध्वंसना शिवलिंग प्रतिष्ठापन कारण दुष्कर्म विमोचन दौर्भाग्यनाशन ज्वरादि सकल रोगहर भक्ति मुक्तिदायक कपटनाटक सूत्रधारिन् लीला विनोदा अगणित कल्याण परिपूर्ण मंगलप्रदा गानलोल गानप्रिया अष्टांग योग निपुण सकल विद्या पारीणा आदिमध्यांतरहित यज्ञकर्ता यज्ञभर्ता षण्मत वैभवा सानुभूति चरिता सकल विद्यापारीण सकल लोकातीत विश्वंभरा विश्वमूर्ते विश्वकार दयास्वरूपा दासजन हृदय कमलविहार मनोवेगगमन भावज्ञ निपुण ऋषिगणगेया भक्तजन मनोरथदायका भक्तवत्सला दीनपोषका दीनमन्दारा सर्वस्वतन्त्र शरणागत रक्षका आर्तत्राणपरायणा एकवीरा असहाय वीरा हनुमान् विजयी भव दिग्विजयी भव दिग्विजयी भव। ॐ जय जय श्री आञ्जनेय केसरी प्रियनंदना वायुकुमारा ईश्वरपुत्र पार्वती गर्भसंभूता वानरनायका सकल वेदशास्त्रपारग संजीवी पर्वतोत्पाटन लक्ष्मण प्राणरक्षक गुह प्राणदायक सीता दुःख निवारण ध्यानमाली शाप विमोचन दुर्दंडी बंध विमोचन नीलमेघ राज्यदायक सुग्रीव राज्यदायक भीमसेनाग्रज धनुंजय ध्वजवाहन कालनेमि संहार मैरावणमर्दन वृत्रासुरभञ्जन सप्तमन्त्रिसुतध्वंसन इन्द्रजितवधकारण अक्षकुमार संहार लङ्किणी भञ्जन रावणमर्दन कुम्भकर्णवधपरायण जम्बुमाली निगदानवाली निबर्हण राक्षसकुलदाहन अशोकवन विदारण लङ्कादहक शतमुखवधकारण सप्तसागरकालसेतुबन्धन निराकार निर्गुण सगुणस्वरूपा हेमवर्ण पीताम्बरधरा सुवर्चला प्राणनायका त्रयस्त्रिंशत्कोट्यद्भुत रुद्रगणपोषका भक्तपालन चतुर कनककुण्डलाभरण रत्नकिरीटहारनूपुरशोभिता रामभक्तितत्परा हेमरम्भावन विमारवज्रक्षन्ताकितमेघवाहना नीलमेघश्यामा सूक्ष्मकाय महाकाय बालसूर्यग्रसन ऋष्यमूकगिरिनिवासका मेरुपीठकार्चन द्रान्ति सदायुधधर चित्रवर्ण विचित्र सृष्टि निर्माणकर्ता अनन्तनाम दशावतारा अघटनाघटन समर्थ अनंत ब्रह्मांड नायका दुर्जन संहारा सज्जन रक्षका देवेन्द्र वंदित सकल लोकाराध्या सत्य संकल्पा भक्त संकल्प पूरका अति सुकुमार देह आकर्धम विनोदलेपना। कोटि मन्मथाकार रणकेळि मर्तन विजृंभमाण सकल लोक कुक्षिंभर सप्तकोटि महामंत्र तंत्र रूप भूत प्रेत पिशाच शाकिनी ढाकिनी विध्वंसन शिवलिंग प्रतिष्ठापन कारण दुष्कर्म विमोचन दौर्भाग्यनाशन ज्वरादि सकल रोगहर भक्ति मुक्तिदायक कपटनाटक सूत्रधारिन् लीला विनोदा अगणित कल्याण परिपूर्ण मंगलप्रदा गानलोला गानप्रिया अष्टांग योग निपुण सकल विद्या पारीणा आदिमध्यांतरहित यज्ञकर्ता यज्ञभर्ता षण्मत वैभवा सानुभूति चरिता सकल विद्या पारीण सकल लोकातीत विश्वंभरा विश्वमूर्ते विश्वकार दया स्वरूपा दासजन हृदय कमल विहार मनोवेगगमन भावज्ञ निपुण ऋषिगणगेया भक्तजन मनोरथदायक भक्तवत्सला दीनपोषका दीनमन्दारा सर्वस्वतंत्र शरणागत रक्षका आर्तत्राणपरायणा एकवीरा असहाय वीरा हनुमान् विजयी भव दिग्विजयी भव दिग्विजयी।